अथ हरिद्रा गणेश कवचम् ईश्वर उवाच शृणु वक्ष्यामि कवचम् सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसंकटात् अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि ओम आमोदश्च शिरः पातु प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिपः गणाक्रीडो नेत्रयुगम् नासायां गणनायकः गणक्रीडान्वितः पातु वदने सर्वसिद्धये जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातु विघ्ननाथश्च वक्षसि गणानां नायकः पातु बाहुयुग्मं सदा मम विघ्नकर्ता च युदरे विघ्नहर्ता च लिंगके गजवक्त्रः कटीदेशे एकदन्तो नितंबके लंबोदरः सदा पातु गुह्यदेशे ममारुढः व्यालयज्ञोपवीती मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घगणाधिपः हारिद्रः सर्वदा पातु सर्वांगे गणनायकः य इदं प्रपठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसंपत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्व आपत्ति प्रशमनं सर्वशत्रुक्षयंकरं ग्रहपीडा ज्वरा रोगा ये चान्ये गुह्यकादयः पठनाद्धारणादेव नाशमायन्ति तत्क्षणात् धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किं अन्यैर सदा आलापैः यत्र आयुर्व्यतामियात् ईश्वर उवाच शृणु वक्ष्यामि कवचम् सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसंकटात् अज्ञात्वा कवचम् देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि ओम आमोदश्च शिरः पातु प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिपः गणाक्रीडो नेत्रयुगम् नासायां गणनायकः गणक्रीडान्वितः पातु वदने सर्वसिद्धये जिह्वायां सुमुखः पातु
ग्रीवायां दुर्मुखः सदा। विघ्नेशो हृदये पातु विघ्ननाथश्च वक्षसि। गणानां नायकः पातु बाहुयुग्मं सदा मम। विघ्नकर्ता च युदरे विघ्नहर्ता च लिंगके। गजवक्त्रः कटिदेशे एकदन्तो नितम्बके। लंबोदरः सदा पातु गुह्यदेशे ममारुढः। व्यालयज्ञोपवीती मां पातु पादयुगे सदा। जापकः सर्वदा पातु जानुजङ्घगणाधिपः। हारिद्रः सर्वदा पातु सर्वांगे गणनायकः। य इदं प्रपठे नित्यं गणेशस्य महेश्वरी। कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं। सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं। सर्वसंपत्प्रदं साक्षात् सर्वदुःखविमोक्षणं। सर्व आपत्ति प्रशमनं सर्वशत्रुक्षयंकरं। ग्रहपीड़ा ज्वरा रोगा ये चान्ये गुह्यकादयः। पठनाद्धारणादेव नाशमायन्ति तत्क्षणात्। धनधान्यकरं देवी कवचं सुरपूजितं। समं नास्ति महेशानि त्रैलोक्ये कवचस्य च। हारिद्रस्य महादेवी विघ्नराजस्य भूतले। किं अन्यैर सदा आलापैः यत्र आयुर्व्यतामियात्। ईश्वर उवाच शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये। पठित्वा पाठयित्वा च मुच्यते सर्वसंकटात्। अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत्। सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। ओम आमोदश्च शिरः पातु प्रमोदश्च शिखोपरि। सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिपः। गणाक्रीडो नेत्रयुगं नासायां गणनायकः। गणक्रीडान्वितः पातु वदने सर्वसिद्धये। जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा। विघ्नेशो हृदये पातु विघ्ननाथश्च वक्षसि। गणानां नायकः पातु बाहुयुग्मं सदा मम। विघ्नकर्ता च युदरे विघ्नहर्ता च लिंगके। गजवक्त्रः कटिदेशे एकदन्तो नितम्बके। लंबोदरः सदा पातु गुह्यदेशे ममारुढः। व्यालयज्ञोपवीती मां पातु पादयुगे सदा। जापकः सर्वदा पातु जानुजङ्घगणाधिपः। हारिद्रः सर्वदा पातु सर्वांगे गणनायकः। य इदं प्रपठे नित्यं
गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसंपत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्व आपत्ति प्रशमनं सर्वशत्रुक्षयंकरं ग्रह पीड़ा ज्वरा रोगा ये चान्ये गुह्यकादयः पठनाद्धारणादेव नाशमायन्ति तत्क्षणात् धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किं अन्यैर सदा आलापैः यत्र आयुर्व्यतामियात् ईश्वर उवाच शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसंकटात् अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि ओम आमोदश्च शिरः पातु प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिपः गणाक्रीडो नेत्रयुगम् नासायां गणनायकः गणक्रीडान्वितः पातु वदने सर्वसिद्धये जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातु विघ्ननाथश्च वक्षसि गणानां नायकः पातु बाहुयुग्मं सदा मम विघ्नकर्ता च युदरे विघ्नहर्ता च लिंगके गजवक्त्रः कटिदेशे एकदन्तो नितंबके लंबोदरः सदा पातु गुह्यदेशे ममारुढः व्यालयज्ञोपवीती मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घगणाधिपः हारिद्रः सर्वदा पातु सर्वांगे गणनायकः य इदं प्रपठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसंपत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्व आपत्ति प्रशमनं सर्वशत्रुक्षयंकरं ग्रह पीड़ा ज्वरा रोगा ये चान्ये गुह्यकादयः पठनाद्धारणादेव नाशमायन्ति तत्क्षणात् धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी
विघ्नराजस्य भूतले किम् अन्यैर सदा आलापैः यत्र आयुर्व्यतामियात्। ईश्वर उवाच शृणु वक्ष्यामि कवचम् सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसंकटात्। अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। ओम आमोदश्च शिरः पातु प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिपः। गणाक्रीडो नेत्रयुगम् नासायां गणनायकः। गणक्रीडान्वितः पातु वदने सर्वसिद्धये जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा। विघ्नेशो हृदये पातु विघ्ननाथश्च वक्षसि। गणानां नायकः पातु बाहुयुग्मं सदा मम। विघ्नकर्ता च युदरे विघ्नहर्ता च लिंगके। गजवक्त्रः कटीदेशे एकदन्तो नितंबके। लंबोदरः सदा पातु गुह्यदेशे ममारुढः। व्यालयज्ञोपवीती मां पातु पादयुगे सदा। जापकः सर्वदा पातु जानुजङ्घगणाधिपः। हारिद्रः सर्वदा पातु सर्वांगे गणनायकः। य इदं प्रपठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसंपत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्व आपत्तिप्रशमनं सर्वशत्रुक्षयंकरं। ग्रहपीडाज्वरा रोगा ये चान्ये गुह्यकादयः। पठनाद्धारणादेव नाशमायन्ति तत्क्षणात्। धनधान्यकरं देवी कवचं सुरपूजितं। समं नास्ति महेशानि त्रैलोक्ये कवचस्य च। हारिद्रस्य महादेवी विघ्नराजस्य भूतले किम् अन्यैर सदा आलापैः यत्र आयुर्व्यतामियात्। ईश्वर उवाच शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसंकटात्। अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। ओम आमोदश्च शिरः पातु प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिपः। गणाक्रीडो नेत्रयुगम् नासायां गणनायकः।
गणक्रीडान्वितः पातु वदने सर्वसिद्धये। जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा। विघ्नेशो हृदये पातु विघ्ननाथश्च वक्षसि। गणानां नायकः पातु बाहुयुग्मं सदा मम। विघ्नकर्ता च युदरे विघ्नहर्ता च लिंगके। गजवक्त्रः कटीदेशे एकदन्तो नितम्बके। लंबोदरः सदा पातु गुह्यदेशे ममारुढः। व्यालयज्ञोपवीती मां पातु पादयुगे सदा। जापकः सर्वदा पातु जानुजङ्घगणाधिपः। हारिद्रः सर्वदा पातु सर्वांगे गणनायकः। य इदं प्रपठे नित्यं गणेशस्य महेश्वरी। कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं। सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं। सर्वसंपत्प्रदं साक्षात् सर्वदुःखविमोक्षणं। सर्व आपत्तिप्रशमनं सर्वशत्रुक्षयंकरं। ग्रहपीडाज्वरारोगा ये चान्ये गुह्यकादयः। पठनाद्धारणादेव नाशमायन्ति तत्क्षणात्। धनधान्यकरं देवी कवचं सुरपूजितं। समं नास्ति महेशानि त्रैलोक्ये कवचस्य च। हारिद्रस्य महादेवी विघ्नराजस्य भूतले। किं अन्यैरसदा आलापैः यत्र आयुर्व्यतामियात्। ईश्वर उवाच शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये। पठित्वा पाठयित्वा च मुच्यते सर्वसंकटात्। अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत्। सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। ओम आमोदश्च शिरः पातु प्रमोदश्च शिखोपरि। सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिपः। गणाक्रीडो नेत्रयुगम् नासायां गणनायकः। गणक्रीडान्वितः पातु वदने सर्वसिद्धये। जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा। विघ्नेशो हृदये पातु विघ्ननाथश्च वक्षसि। गणानां नायकः पातु बाहुयुग्मं सदा मम। विघ्नकर्ता च युदरे विघ्नहर्ता च लिंगके। गजवक्त्रः कटीदेशे एकदन्तो नितम्बके। लंबोदरः सदा पातु गुह्यदेशे ममारुढः। व्यालयज्ञोपवीती मां पातु पादयुगे सदा। जापकः सर्वदा पातु जानुजङ्घगणाधिपः।
हारिद्रः सर्वदा पातु सर्वांगे गणनायकः य इदं प्रपठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसंपत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्व आपत्ति प्रशमनं सर्वशत्रुक्षयंकरं ग्रहपीडाज्वरा रोगा ये चान्ये गुह्यकादयः पठनाद्धारणादेव नाशमायन्ति तत्क्षणात् धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किं अन्यैरसदा आलापैः यत्र आयुर्व्यतामियात् ईश्वर उवाच शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसंकटात् अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि ओम आमोदश्च शिरः पातु प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिपः गणाक्रीडो नेत्रयुगम् नासायां गणनायकः गणक्रीडान्वितः पातु वदने सर्वसिद्धये जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातु विघ्ननाथश्च वक्षसि गणानां नायकः पातु बाहुयुग्मं सदा मम विघ्नकर्ता च युदरे विघ्नहर्ता च लिंगके गजवक्त्रः कटीदेशे एकदन्तो नितंबके लंबोदरः सदा पातु गुह्यदेशे ममारुढः व्यालयज्ञोपवीती मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घगणाधिपः हारिद्रः सर्वदा पातु सर्वांगे गणनायकः य इदं प्रपठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसंपत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्व आपत्ति प्रशमनं सर्वशत्रुक्षयंकरं ग्रहपीडाज्वरा रोगा ये चान्ये गुह्यकादयः पठनाद्धारणादेव नाशमायन्ति तत्क्षणात् धनधान्यकरं देवी कवचं सुरपूजितं
समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किम् अन्यैर सदा आलापैः यत्र आयुर्व्यतामियात् ईश्वर उवाच शृणु वक्ष्यामि कवचम् सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसंकटात् अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि ओम आमोदश्च शिरः पातु प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिपः गणाक्रीडो नेत्रयुगम् नासायां गणनायकः गणक्रीडान्वितः पातु वदने सर्वसिद्धये जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातु विघ्ननाथश्च वक्षसि गणानां नायकः पातु बाहुयुग्मं सदा मम विघ्नकर्ता च युदरे विघ्नहर्ता च लिंगके गजवक्त्रः कटीदेशे एकदन्तो नितंबके लंबोदरः सदा पातु गुह्यदेशे ममारुढः व्यालयज्ञोपवीती मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घगणाधिपः हारिद्रः सर्वदा पातु सर्वांगे गणनायकः य इदं प्रपठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसंपत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्वापत्तिप्रशमनं सर्वशत्रुक्षयंकरं ग्रहपीडाज्वरारोगा ये चान्ये गुह्यकादयः पठनाद्धारणादेव नाशमायन्ति तत्क्षणात् धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किम् अन्यैर सदा आलापैः यत्र आयुर्व्यतामियात् ईश्वर उवाच शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसंकटात् अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि ओम आमोदश्च शिरः पातु प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिपः
गड़ा क्रीडो नेत्रयुगम नासायाम गणनायकः गड़ क्रीडान्वितः पातु वदने सर्वसिद्धये जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातु विघ्ननाथश्च वक्षसि गणानां नायकः पातु बाहुयुग्मं सदा मम विघ्नकर्ता च युदरे विघ्नहर्ता च लिंगके गजवक्त्रः कटीदेशे एकदन्तो नितंबके लंबोदरः सदा पातु गुह्यदेशे ममारुढः व्यालयज्ञोपवीती मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घगणाधिपः हारिद्रः सर्वदा पातु सर्वांगे गणनायकः य इदं प्रपठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसंपत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्व आपत्तिप्रशमनं सर्वशत्रुक्षयंकरं ग्रहपीडाज्वरारोगा ये चान्ये गुह्यकादयः पठनाद्धारणादेव नाशमायन्ति तत्क्षणात् धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किं अन्यैर सदा आलापैः यत्र आयुर्व्यतामियात् ईश्वर उवाच शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसंकटात् अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि ओम आमोदश्च शिरः पातु प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिपः गणाक्रीडो नेत्रयुगम् नासायां गणनायकः गणक्रीडान्वितः पातु वदने सर्वसिद्धये जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातु विघ्ननाथश्च वक्षसि गणानां नायकः पातु बाहुयुग्मं सदा मम विघ्नकर्ता च युदरे विघ्नहर्ता च लिंगके गजवक्त्रः कटीदेशे एकदन्तो नितंबके लंबोदरः सदा पातु गुह्यदेशे ममारुढः व्यालयज्ञोपवीती मां पातु पादयुगे सदा
जापकः सर्वदा पातु जानुजङ्घगणाधिपः। हारिद्रः सर्वदा पातु सर्वांगे गणनायकः। य इदं प्रपठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसंपत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्व आपत्तिप्रशमनं सर्वशत्रुक्षयंकरं ग्रहपीडाज्वरारोगा ये चान्ये गुह्यकादयः। पठनाद्धारणादेव नाशमायन्ति तत्क्षणात्। धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च। हारिद्रस्य महादेवी विघ्नराजस्य भूतले किं अन्यैरसदा आलापैः यत्र आयुर्व्यतामियात्। इति विश्वसारतंत्रे हरिद्रागणेशकवचं संपूर्णम्।